सुप्रभातं सर्वेभ्यः सर्वाभ्यश्च नमो नमः। नारायणीयं तृतीया सर्गस्य दशमः श्लोकः। किमुक्तैर्भूयोभिस्तवहि करुणायावधुदियात् अहं तावदेव प्रयित विविधार्थ प्रलपितः पुराकृप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्ति व्यक्तं नतिनुति निषेवा विरचयन् यथाशक्ति व्यक्तं नतिनुति निषेवा विरचयन्। भो वरद रथालापेन किं प्रयोजनं भवतः कृपानुग्रहार्थम् अत्रैव भवतः विग्रहस्य अग्रे स्थित्वा भवन्तं नत्वा नत्वा भवतः गुणकीर्तनान् गीत्वा भवतः सेवां कृत्वा मम कालयापनं करोमि इति।